एतत् चलति आरम्भः अस्ति मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। प्रियांशः छात्राः, मया बारं उच्यते यत् भवतां महत् सौभाग्यमस्ति यत् तादृशाः आचार्याः पाठयितुम् आगच्छन्ति, स्वीकृतिं दत्तवन्तः, यत् भवतां महत् सौभाग्यमस्ति इति बारं अहं ब्रवीमि। इदानीं ये पाठयितुं समागताः सन्ति ते अस्माकमेव व्याकरणविद्याशाखायाः महान्तः आचार्याः एते आसन्। सम्पूर्णेऽपि भारतवर्षे लब्धप्रतिष्ठा आचार्याः एते वर्तन्ते। इदानीं राजस्थाने यावन्तः महाविद्यालयाः सन्ति, यावन्तः विद्यालयाः सन्ति, तत्र यदि ये अध्यापकाः इदानीं नियुक्ताः वर्तन्ते, पाठयन्तः विद्यन्ते, तत्र यद् वयं गत्वा पृच्छामः यत् भवान् कस्य छात्रः, तदानीं ते सर्वेपि वदन्ति एकस्वरेण अहम् आचार्याणां श्रीधर मिश्र महोदयानाम् अहं छात्रोऽस्मि इति तावत् एतेषां तावत् अध्यापनमस्ति। एतेषां कृते अहं बारं ब्रवीमि यत् अधीतमध्यापितम् अर्जितं यशः इति युक्तिं सर्वथा चरितार्थयन्तः एते वर्तन्ते। एतेषाम् अध्ययनमपि तादृशेभ्यः गुरुभ्यः, यतोहि गुरौ बहुवचनं कर्तव्यम् इति कृत्वा बहुवचनं मया कृतं, तादृशेभ्यः गुरुभ्यः एतेषाम् अध्ययनं जातं। यैः नागेशभट्टस्य उपाधि लब्धा आसीत् ते प्रातस्मरणीयाः वर्तन्ते आचार्य वेदानंद झा महोदयाः। तादृशेभ्यः गुरुभ्यः एतेषाम् अध्ययनं जातम्। अतः अधीतमध्यापित तथा च इदानीं यावत् एते अध्यापयन्तः वर्तन्ते, यद्यपि एते अस्माकमेव वर्तन्ते, अत्रैव आसन्, इदानीम् उच्चपदं प्राप्य केन्द्रीय संस्कृत विश्वविद्यालयस्य रणवीर परिसरे एते निदेशकाः सन्ति। किन्तु इदानीमपि तत्रापि निदेशकाः सन्तोपि प्रायः निदेशकाः न अध्यापयन्ति, किन्तु अस्माभिः श्रूयते दृश्यते च एते तत्र अध्यापयन्तः भवन्ति, कक्षायाम् अपि संलग्नाः भवन्ति। यद्यपि प्राशासनिक बहूनि कार्याणि भवन्ति, तदानीमपि एते अध्यापनकर्मणि व्यापृताः भवन्ति। तादृशमस्ति एतेषाम् अध्यापने प्रीतिः। तादृशान् आचार्यान् इदानीं साक्षात् अहं निवेदये। एतेषां विषये तु बहु वक्तुं शक्यते, यतोहि बहुकालात् तावत् यदि सः तावत् अत्रैव अहं पाठयन् अस्मि। अतः तावत् एतेषां विषये किं वा अधिकं ब्रवीमि, अधिकं यदि ब्रूमः तर्हि आदिनं तावत् वक्तुं शक्यते। एतेषां यादृशाः गुणाः सन्ति तेषां गुणानां यावत् समाप्तिः न भविष्यति। अतः इदानीं साक्षात् इदानीं नरेश सिंह महोदयम् अनुरुन्धे यत् अग्रिमं कार्यक्रमं सञ्चालयन्तु। आचार्य स्वागतार्थं भवतां सर्वेषां महत् सौभाग्यमस्ति यत् एते स्वीकृतिं दत्तवन्तः अत्र आगत्य पाठयिष्यन्ति। आचार्याणां स्वागतार्थम् अहम् आचार्यां निवेदयामि।
तर्हि भवतां समेषां सौभाग्यात् एते महान्तः ध्रुवः तत्र तावत् उपलब्धाः सन्ति। अतः साक्षात् एव भवन्तः पठन्तु। एते स्वरूपाणाम् एकशेष एक विभक्तसूत्रात् तावत् पाठयिष्यन्ति। एतेषां कृते दत्तमस्ति। इतः प्राक् मन्ये मनोरमा समाप्ता अस्ति। इतः प्राक् नहीं, इतः प्राक् न जाता। तर्हि अहं चिन्ता मास्तु, अहं पाठयिष्यामि। यदवशिष्यते मूलं तत् अहं पाठयिष्यामि। इदानीम् एते साक्षात् स्वरूपाणां, यतोहि स्वरूपाणाम् एकशेष विभक्तमिति दत्तम् आसीत्, अतः एते साक्षात् ततः एव पाठनीयाः भविष्यन्ति। अहं यदवशिष्यते तदर्थम् अहमस्मि पाठयिष्यामि। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायको। सृष्टौ या सर्गरूपा जगदवनविदौ पालिनी या च रौद्रे संहारे चापि यस्या जगदिदमखिलं क्रीडनं या पराख्या पश्यन्ति मध्यमाथो तदनु भगवती वैखरी वर्णरूपा सा स्मद्वाचं प्रसन्ना विधिहरिगिरशाराधिता लङ्करोतु वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। परम सम्माननीय केंद्रीय संस्कृत विश्वविद्यालयस्य अस्य जयपुर परिसरस्य व्याकरण विभागस्य समन्वयकाः आचार्य विष्णुकांत पांडे वर्याः, आचार्याः यथा महान्तः विद्वांसः वैयाकरणाः सन्ति तथैव एते विनम्राः सन्ति। एतेषां पाण्डित्यम् अस्माभिः बहुधा दृष्टं श्रुतं च। छात्राणाम् अध्यापने एतेषां यद् वैशिष्ट्यं भवति सर्वतः अपि सर्वदैव छात्राः एनां मण्डलीकृत्य स्थिताः भवन्ति स्म। कक्षायामपि एतेषाम् आत्ममेतद् वर्तते यत् आत्मानम् अवरं विज्ञापयन्ति। एते अस्माकं कृते एतत् परं सौभाग्यं वर्तते यद् अस्माकं विश्वविद्यालयेन इदानीं शास्त्रस्य संरक्षणं, शास्त्रस्य संवर्धनं, शास्त्रस्य च गभीरं ज्ञानं कथं सुरक्षितं स्यात् एतदर्थम् एष प्रकल्पः विश्वविद्यालयेन अनुष्ठीयते। एतदर्थम् अस्माकं कुलपति महोदयाः मान्यमान्याः आचार्य श्री निवास वर्केरी वर्याः हृदयेन श्रद्धम् अभिवाद्यन्ते इति। भवन्तः सर्वेपि चिताः सन्ति इति कृत्वा भवन्तः सर्वेपि प्रामाणिकाः विद्वांसः सन्ति, नात्र सन्देहः। भवतां समेषां परीक्षणं पूर्वं जातं, तदनन्तरमेव भवताम् अत्र प्रवेशः जातः अस्ति इत्येव प्रमाणीकरोति यत् भवन्तः अपि युवानः सन्तोपि विद्वांसः सन्ति इति नात्र सन्देहः। अस्माकं विश्वविद्यालयस्य एतदपि वैशिष्ट्यं भवति, ये योग्याः युवानः पण्डिताः छात्राः भवन्ति ते सद्य एव अध्यापने चिताः भवन्ति। तस्य उदाहरणमेव अस्माकम् एतौ द्वौ युवानौ शिष्यौ वर्तेते। तत्र अभिषेकः इदानीं यद्यपि असौ साहित्यस्य छात्रः आसीत्, परञ्च एतेषां पाण्डित्यं न केवलं साहित्ये अपि तु व्याकरणे, न्याये, इतरेष्वपि अनेकेषु शास्त्रेषु आसीत्। अत एव अखिलभारतीयस्पर्धासु नैकवारं नैकपदं
स्वर्णपदकं रजतपदकम् अन्यच्च पदकम् अनेन अधिगतम् अस्ति। एतदस्माकं परिसरस्य विश्वविद्यालयस्यापि सौभाग्यं यत् अस्माकं युवानः पण्डिताः छात्राश्च अस्माकमेव विश्वविद्यालये परिसरे अध्यापकत्वेन नियुक्ताः भवन्ति। तथैव ये द्वितीयः अस्माकं व्याकरण विभागस्य इदानीं प्राध्यापकत्वेन नियुक्ताः सन्ति। एतेपि अस्माकं परिसरस्य पूर्वतनछात्राः एव आसन्, पुनः इदानीम् अत्र अध्यापकत्वेन नियुक्ताः सन्ति। अतः एते सर्वेपि अभिवाद्याः सन्ति। भवतां सर्वेषां परिचयस्तु नास्त्येव, परञ्च अध्यापनकाले एवं भवति यदि कस्यचित् छात्रस्य नाम उच्चारणं क्रियते चेत् तदा स छात्रः आत्मानम् अनुकूलताम् अनुभवति, स्नेहाभिषिक्तं च मनुते। अतः छात्राणां परिचयोऽपि आवश्यकः अस्ति इति कृत्वा एकैकं स्वकीयं नाम कुत आगताः इति एकैकम् एकेन द्वित्रावाक्येन भवन्तः इदं वक्ष्यन्ति, येन ममापि ज्ञानं स्यात् यत् कस्मात् स्थानात् कः छात्रः अत्र आगतः अस्ति। अहं धीरज त्रिपाठी केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरस्य व्याकरण विद्याशाखायाः शास्त्री द्वितीयवर्षस्य छात्रोऽस्मि। नमो नमः गुरवः। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री सदाशिव परिसरस्य पुरस्थितः व्याकरण विभागस्य छात्रोऽस्मि। नमो नमः। अहं रत्नी वलाई, अहं जयपुर परिसरतः अस्मि, व्याकरण विभागस्य द्वितीयवर्षस्य छात्रा अस्मि। नमो नमः भगवान्। अहं शिवानी अस्मि, श्रीमद्दयानन्द कन्या गुरुकुल चोटिपुरातः अहम् अत्र आगता अस्मि। अहं शास्त्री प्रथमवर्षे आगता अस्मि। नमो नमः भगवान्। मम पिता नाम सुरेश अस्ति। अहं कन्या गुरुकुल चोटिपुरात् समागता अस्मि। अहम् उत्तरमध्यमायाः छात्रा अस्मि। नमो नमः भगवान्। मम नाम प्रियंका अस्ति। अहं कन्या गुरुकुल चोटिपुरायाः छात्रा अस्मि। अहं शास्त्री द्वितीयवर्षस्य छात्रा अस्मि। नमो नमः। अभिधानं नंदिनी। अहं चोटिपुरायाः श्रीमद्दयानन्द कन्या गुरुकुल चोटिपुरायाः छात्रा अस्मि। अहम् उत्तरमध्यमायाः प्रथमवर्षे पठामि। श्री गुरुचरणकमलेभ्यो नमः। मम नाम केशव प्रसाद गौडः अस्ति। अहं केन्द्रीय संस्कृत विश्वविद्यालय संबद्धस्य हरिद्वारस्थस्य श्री भगवानदास आदर्श संस्कृत महाविद्यालये शास्त्री द्वितीयवर्षे अध्ययनरतोऽस्मि। नमो नमः आचार्येभ्यः। अहं शिखरः केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरस्य व्याकरण विद्याशाखायाः शास्त्री प्रथमवर्षस्य छात्रोऽस्मि। नमो नमः आचार्येभ्यः। अहम् उज्ज्वल कुमार पाण्डेयः केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरस्य व्याकरण विद्याशाखायाः शास्त्री द्वितीयवर्षस्य छात्रोऽस्मि। नमो नमः गुरुभ्यः। मम नाम तुषारः। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरस्य व्याकरण विद्याशाखायाः छात्रोऽस्मि। लखनऊ परिसरस्य पञ्चछात्राः अस्मि। इतोपि अधिकं वा? बहु समीचीनं। नमांसि गुरवः। मम नाम लोकेशः। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य देवप्रयागस्थ श्री रघुनाथ केन्द्रीय परिसरे व्याकरण विद्याशाखायां शास्त्री द्वितीयवर्षे अध्ययनरतोऽस्मि। नमो नमः। मम नाम वेदश्रीः कुलकर्णी। अहं कविकुलगुरु कालिदास संस्कृत विश्वविद्यालय रामटेकं। नमो नमः भगवान्। मम अभिधानं जिज्ञासा। अहं कन्या गुरुकुल चोटिपुरायाः छात्रा अस्मि। उत्तरमध्यमकक्षायां पठामि। मम नाम रम्या। अहं शृङ्गेरी परिसरस्य शास्त्रीय द्वितीयवर्षे अध्ययनं करोमि। नमो नमः आचार्य। मम नाम हर्षा वैद्य इति। अहं श्री राजीव गांधी परिसरतः अस्मि। शास्त्री द्वितीयवर्षीया छात्रा। मम नाम इति वदे। नामः न। मम नाम नाम विसर्गः न। नामन शब्दः अस्ति। नमो नमः। अहं सत्यप्रकाश तिवारी। अहं केन्द्रीय संस्कृत विश्वविद्यालय लखनऊ परिसरतः अस्मि। अहं शास्त्री द्वितीयवर्षे अध्ययनरतोऽस्मि। गुरुभ्यो नमः। अहं राघव झा केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री राजीव गांधी परिसरतः।
नमो नमः। अहं ध्रुव कृष्णकांत पुरोहितः। अहं श्री सोमनाथ संस्कृत विश्वविद्यालये आचार्य द्वितीय वर्षे पठामि। नमो नमः। अहं विपिन मिश्रः। अहं श्री रंगलक्ष्मी आदर्श संस्कृत महाविद्यालयस्य वृन्दावनस्य व्याकरण विभागस्य शास्त्रीय वर्षस्य अहं छात्रोऽस्मि। गुरुभ्यो नमः। अहम् अक्षयभट्टः। अहं शृङ्गेरी वरिष्ठः आगतोऽस्मि। नमो त्रिपुरा गुरुकुले शास्त्री प्रथम वर्षे अध्ययनरता अस्मि। गुरुभ्यो नमः। ममाभिधानं प्रशान्तकुमारः। अहं केन्द्रीय संस्कृत विश्वविद्यालय वेदव्यास परिसरे शास्त्री द्वितीय वर्षे पठामि। नमो नमः। मम नाम विमल तिवारी। अहं केन्द्रीय संस्कृत विश्वविद्यालय वेदव्यास परिसरतः अस्मि। नमो नमः। मम नाम आशीष चौहानः। अहं केन्द्रीय संस्कृत विश्वविद्यालये वेदव्यास परिसरे शास्त्री द्वितीय वर्षस्य छात्रोऽस्मि। प्रणमामि गुरुवर्यः। अहं वागीशः केन्द्रीय संस्कृत विश्वविद्यालय से जयपुर परिसर से व्याकरण विद्या शाखाया शास्त्री प्रथम वर्ष से छात्रोऽस्मि। नमो नमः। मम नाम तुषारः। केन्द्रीय संस्कृत विश्वविद्यालय से जयपुर परिसर छात्रोऽस्मि। गुरुभ्यो नमः। सारस्वतोऽहं हर्षितः। जयपुर परिसरे अहं शास्त्रीय प्रथम वर्षे पठामि। मोहित शर्माहं केन्द्रीय संस्कृत विश्वविद्यालय वेदव्यास परिसरे व्याकरण विद्या शाखायां शास्त्री द्वितीय वर्षे अधीयानः अस्मि। सम्यक् अस्तु अस्तु। इदानीं प्रकृतम् अनुसराम्। इदानीं सर्वोऽपि परिसरः मया पूर्वतः दृष्टः अस्ति। इदानीं नूतनाः छात्राः एते सन्ति। भवन्तः न दृष्टाः सन्ति, यतोहि भवन्तः बालाः सन्ति। अस्माकं गमनं प्रागेव तत्र आसीत् इति कृत्वा इदानीं भवतां समेषां कृते साधुवादः अस्ति। भवन्तः सर्वेपि योग्याः सन्ति, यतोहि अस्माकं काले तादृशं सौविध्यं नासीत् यादृशं सौविध्यम् इदानीं परिसरेषु अन्यस्यां वा संस्थायां वर्तते। एतादृशं वातानुकूलितं भवनं नासीत्। एतादृशं सौख्यमपि नासीत्। यत्र कश्चित् गुरुर्भवति तत्र महाविद्यालये गुरुर्गृहे गत्वा छात्रः अध्ययनं करोति स्म। परन्तु इदानीं सौविध्यं लब्धं यत् क्वापि भवन्तः गन्तुम् अर्हन्ति, कस्माश्चिदपि गुरोः विद्यां ग्रहीतुं शक्नुवन्ति। एतत् सौभाग्यं वर्तते। अस्तु, इदानीं प्रौढमनोरमा ग्रन्थम् आधारीकृत्य तस्य शब्दरत्न टीकाम् आधारीकृत्य व्याख्यानम् इदानीं प्रचलति। परञ्च कस्यचिदपि विषयस्य शुभारम्भात् प्राक् पूर्वज्ञानेन सम्बद्धम् आवश्यकं भवति। नो चेत् ज्ञायते मध्ये कः पाठः जातः, तेन पाठेन सम्बद्धः अस्ति न वा इति कदाचित् विचिकित्सा भवति। अतः कस्यचिदपि नूतनस्य पाठस्य शुभारम्भात् प्राक् पूर्ववर्ती पाठस्य उल्लेखः आवश्यकः अस्ति। अयं हि प्रसङ्गः अजन्तपुलिङ्गप्रकरणस्य अस्ति। वयं जानीमः एव यद् व्याकरणस्य द्विधा परम्परा वर्तते। एका प्राचीना परम्परा अस्ति यत्र अष्टाध्याय्याः क्रमेण अध्ययनम् अध्यापनं भवति। तस्मिन् क्रमे यथा अष्टाध्याय्याः सूत्रम् अस्ति तदनुसारमेव अध्ययनम् अध्यापनं भवति। यथा काशिकायां तस्य अध्ययनं, महाभाष्यस्य वा अध्ययनं तेनैव क्रमेण भवति। तत्र सौविध्यम् अस्ति यत् कस्मात् सूत्रात् कस्य पदस्य अनुवृत्ति
कियद् यावत् भवति इति सम्यक्तया ज्ञातुं शक्यते इति सौकर्यं भवति। उदाहरणार्थं वदामि, उपदेशे अजनुनासिक इत्येकं सूत्रम् अस्ति। अस्मिन् सूत्रे इत पदमस्ति। अस्य इत पदस्य अनुवृत्तिः हलन्त्यम् इत्यत्र आगच्छति। अतः हलन्त्यम् इति सूत्रे इत पदस्य उच्चारणस्य आवश्यकता एव न भवति। एवं च एतसंज्ञकानि यावन्ति सूत्राणि भवन्ति तेषु सर्वेष्वपि सूत्रेषु इत पदस्य अनुवृत्तिर्जायते। एवमेव उपदेश पदस्यापि अनुवृत्तिर्जायते। अतः एकेनैव सूत्रेण अनेकानि सूत्राणि साध्यन्ते इति सरलं भवति। परञ्च अनेकानि सूत्राणि अधीतानि अधिगतानि सन्त्यपि अस्य उदाहरणं किमिति कथञ्च तत् उदाहरणम् अस्माभिः ज्ञेयम् इति कठिनं भवति। अतएव लक्ष्यानुसारी व्याकरणं भवेत् इति विद्वद्भिः वैयाकरणैश्च चिन्तितम्। लक्ष्यम् अनुद्देश्य लक्ष्यं दृष्ट्वा अस्य लक्ष्यस्य सिद्ध्यर्थं किं किं सूत्रम् आवश्यकम् इति तैः चिन्तितं, तदनुसारी व्याख्यानं कृतम् इति प्रक्रियानुसारी व्याकरणं भवति। अतः सिद्धान्तकौमुदी तथैव अस्ति, प्रक्रियानुसारी वर्तते। लक्ष्यस्य सिद्ध्यर्थं यत् सूत्रं यस्य नियमः आवश्यकः तस्यैव सूत्रस्य तस्यैव नियमस्य तत्र उल्लेखः क्रियते इति। अतः सिद्धान्तकौमुद्यां यत् प्रकरणस्य कल्पना वर्तते स तथैव कल्पना वर्तते। परन्तु इदमपि भवद्भिः ध्यातव्यं यत् अस्माकं व्याकरणस्य सर्वमपि प्रकरणं माहेश्वर सूत्रानुसारी वर्तते। यतोहि माहेश्वर सूत्रेषु वर्णानां यः उपदेशः अस्ति तत्र यादृशः क्रमः अस्ति अ इ उ अनेनैव क्रमेण सर्वेषां प्रकरणानामपि विभागः कृतः अस्ति। अतएव तत्र माहेश्वर सूत्रेषु प्रथमम् अचवर्णाः सन्ति, अनन्तरं हलवर्णाः सन्ति। अतः सन्धि प्रकरणेपि प्रथमम् अच् सन्धि प्रकरणं, तदनन्तरं हल सन्धि प्रकरणं कृतमस्ति। परञ्च केचन वर्णाः एतादृशाः अपि सन्ति येषाम् उल्लेखः माहेश्वर सूत्रेषु न दृश्यते। तेषां तत्र योगः न अस्ति, परञ्च प्रयोगस्तु दृश्यते। अतः एतादृशाः वर्णाः अयोगवाः उच्यन्ते। नास्ति वर्णसमाम्नाये योगः, येषां ते अयोगाः वाहयन्ति प्रयोगं निर्वाहयन्ति इति वाः। अयोगाश्च ते वाः अयोगवाः। अर्थात् येषां माहेश्वर सूत्रेषु उपदेशः न सन्ति परञ्च प्रयोगः दृश्यते, एतादृशाः वर्णाः अयोगवाः उच्यन्ते। महाभाष्येऽपि जिज्ञासितं के पुनरयोगवाः। तत्रैव उक्तं समाहितं च अनुस्वार विसर्ग जिह्वा मूल्यो पद्मान्य यमाः इति। एतेषाम् उल्लेखः नास्ति परञ्च प्रयोगे दृश्यते इति। अतः अयोगवाहेषु विसर्गः अन्यतमः, जिह्वामूल्यः अन्यतमः, उपद्मानीयश्चान्यतमः। एतेषामपि विवेचनं भवेत्। एतदर्थं तत्र विसर्ग संधि प्रकरणं समाहितम् अस्ति। पुनश्च वर्णानाम् उपदेश प्रसंगे पदं भवति सुप्तिगन्तं तिङन्तं च। यावच्च पदं न भवेत् तावच्च तस्मिन् प्रयोगार्हता नागच्छति। भाष्यकारः ब्रूते अपदं न प्रयुञ्जीत। अतः पदं किमिति जिज्ञासायां विभक्त्यन्तं पदम् अथवा सुप्तिगन्तं पदम् इति भवद्भिर्ज्ञायत एव। अतः यावत् विभक्तेः प्रयोगः न क्रियते तावत् तत् परिनिष्ठितं न भवति। अपरिनिष्ठितं न भवति चेत् साधु न भवति।
तस्य प्रयोगे धर्म न भवति। अतः परिनिष्ठितत्वम् आगच्छेत् एतदर्थं तत्र पदत्वम् आगच्छेत्, पदत्वम् आगच्छेत् एतदर्थं तत्र सुक्तिं प्रत्ययानां प्रयोगः भवेत्। तस्मिन् एव प्रयोगे सुबन्तं यत् पदम् अस्ति तस्य निर्वचन प्रसंगे उल्लेखः कृतः अस्ति। अतएव तस्य अजन्त पुलिंग प्रकरणम् अस्ति। यतः लिंगमपि त्रिविधम् अस्ति, पुलिंगं, स्त्रीलिंगं, नपुंसकलिंगं च। अतः पुंस्त्वस्य प्राधान्यं भवति, अतएव पुलिंगस्य प्रयोगः अस्ति। अतः अजन्त पुलिंग प्रकरणस्य समारंभः यदा कृतः अस्ति तत्रैव अस्यापि सूत्रस्य उल्लेखः कृतः अस्ति। पद संज्ञा निर्माणार्थं सुप इति पदं भवन्तः विभक्ति, तत्र स्वादि एकविंशति प्रत्ययाः भवन्ति। यद्यपि प्रत्ययानां द्योतकत्वम् अस्माभिः अङ्गीक्रियते, यतोहि क्वचित् प्रत्ययः नापि भवति तथापि अर्थः ज्ञायते एव। वाक् अत्र काचित् विभक्तिः नास्ति तथापि ज्ञायते, स्त्रीलिङ्गः अस्ति तथापि ज्ञायते, एकवचनस्य प्रयोगः अस्ति। अतएव अस्माभिः तत्र द्योतकत्वम् अनुभूयते। असतः अपि असत्याम् अपि तस्याम् अर्थबोधः जायते एव। अतएव पंचप्रातिपदिकार्थः अस्माभिः अङ्गीक्रियते। प्रातिपदिकस्यैव पंच अर्थाः अस्माभिः ज्ञायन्ते। प्रवृत्तिनिमित्तं व्यक्ति लिंगं संख्या कारकं चेति पंचकं प्रातिपदिकार्थम् इति भवन्तः जानन्ति एव। अतएव प्रातिपदिका एकत्वस्य व्यक्तेः बोधनाय जातेर्वा बोधनाय तत्र विभक्ति सु इति क्रियते। एवं च रामः इत्यस्य सिद्धिर्जायते। तत्र प्रातिपदिक संज्ञायाः अपि सूत्रं भवद्भिः पूर्वता एव अधिगतम्। अधीतं च प्रातिपदिक संज्ञायाः सूत्रद्वयं भवद्भिः रचितं स्यात्। तत्र प्रथमं सूत्रम् अर्थवद धातुरः प्रत्ययः प्रातिपदिकं, द्वितीयं च सूत्रं कृतद्धितसमासाश्च इति। इदानीं विचिकित्सा भवति। यथा जनद्वयस्य बोधः स्यात् तथा किं करवाणि इति। यथा रामद्वयमस्ति, अतः एकः रामः अपरोऽपि रामः। एकः रामः दासते रामः, अपरश्च रामः बलरामः स्यात्। रामद्वयस्य बोधनाय किं करवाणि इति। तदा यदा रामश्च इति द्वन्द्वसमासः क्रियते तदा रामद्वयमस्ति। इदानीं जिज्ञासा भवति, यदा द्वन्द्वसमासः क्रियते तत्र चार्थे द्वन्द्वः इति सूत्रेण द्वन्द्वसमासः भवति। के चार्था तत्रैव लिखितं समुच्चय अन्वाचय इतरेतर योग समाहाराश्चार्थः। यदा इतरेतर योग द्वन्द्वः क्रियते चेत् तदा द्वन्द्वस्यापि प्रसक्तिर्भवति। परञ्च वदति अयि भो ध्यातव्यं, यदि द्वन्द्वस्य विषये कदाचित् सरूपाः शब्दाः स्युः तदा तत्र एक एव शिष्यते। सरूपाणाम् एकशेष एकविभक्तौ। अतः अस्माभिः दृष्टं राम राम इति उभयत्र आनुपूर्वी स्वरूपता अस्ति। अतः सरूपाणां समानं रूपं येषां ते स्वरूपाः। अर्थात आनुपूर्वी वर्ण समानाः यत्र स्युः एतादृशाः यदि अनेके शब्दाः एतादृशानि यदि अनेकानि पदानि स्युः तत्र एक एव शिष्यते। अतः राम इति द्वितीयोऽपि राम इति। अतः अत्र द्वयोः राम शब्दयोः आनुपूर्वी समानता अवलोक्यते। अतः तेषु एकः शिष्यते, तेन राम इति। पुनः जिज्ञासा भवति, यः शिष्टः अस्ति तेन तु तस्यैव बोधः स्यात्। वदति यः शिष्यते
स लुप्यमानस्याप्यर्थः विदायी एतेन एता यः सृष्टः सा द्वितीयं यत् लुप्तम् अस्ति तस्यापि अर्थं बोधयति वदति नाहम् एक एव मया सह अन्योऽपि आसीत् सोऽपि ज्ञातव्यः इति अतः सृष्टेऽपि एके एकस्मिन् वा द्वयोर्बोधः जायते अतएव द्वित्वबोधनाय तत्र द्वैतयोर्द्विवचनैकवचने इति सूत्रेण तत्र द्विवचने औविभक्तिरायाति तेन रामौ इति वृद्धौ कृतायां रामौ इति निष्पद्यते इति। इदानीं सूत्रस्य अर्थविचारः क्रियते। प्रथमम् एकैकं पदं पदार्थस्य अस्माभिः ज्ञातव्यः। स्वरूपाणाम् एकशेष एकविभक्तौ। इदानीं पदच्छेदः अस्माभिः कृतः। स्वरूपाणाम् एकशेष एकविभक्तौ इति पदच्छेदः अस्माभिः कृतः। यत् प्रथमं पदमस्ति स्वरूपाणां तत्र बहुव्रीहि समासः अस्ति। समानं रूपं येषां ते स्वरूपाः तेषां स्वरूपाणाम् इति। अवगतम्? अत्र समान शब्दस्य स्थाने स आदेशः भवति। ज्योतिर्जनपद रात्रि नाभि नाम गोत्र रूप वर्ण वयोवचन बन्धुषु इति एकं सूत्रं वर्तते। तस्य सूत्रस्य अयम् अर्थः अस्ति यदि एतानि पदानि अग्रिमे स्युः तदा समान इत्यस्य स्थाने स आदेशः भवति। अतः अत्र रूप इति पदम् अस्ति। अतः रूप शब्दे परे समान शब्दस्य स आदेशः जायते तेन स्वरूप इति। परञ्च रूप शब्दं नपुंसकलिङ्गकं वर्तते। परञ्च अत्र बहुव्रीहि समासः कृतः अस्ति। बहुव्रीहि समासे अन्य पदार्थस्य प्राधान्यता भवति। अतः तत्र यल्लिङ्गं भवति तद् विशेष्यानुगुणं भवति, विशेष्य निघ्नं भवति। अतः विशेष्यं यदि पुल्लिङ्गत्वेन युज्यते चेत् तदा तस्य पुल्लिङ्गे प्रयोगः। अतएव समासे कृते तत्र पुल्लिङ्गस्य प्रयोगः कृतः अस्ति तेन स्वरूपाः इति। षष्ट्या बहुवचने स्वरूपाणाम् इति। अत्र पुनर्विचारः क्रियते यत् षष्ठीकृतं स्वरूपाणाम्। अत्र षष्ठी कथमिति तदा तत्र जिज्ञास्यते। अत्र निर्धारणे षष्ठी अस्ति। यतस्य निर्धारणम् इति अस्माभिः ज्ञातमेव। जाति गुण क्रिया संज्ञासु यत्र निर्धार्यते पृथक् क्रियते तत्र षष्ठी सप्तमी विभक्तिर्भवति। गवां गोषु वा कृष्णा बहुक्षीरा। अत्र कृष्णा इति गुणवाचकम् अस्ति। अतएव तत्र षष्ठी विभक्ति सप्तमी वा विभक्तिः कृता अस्ति। यथा निर्धारणम् अर्थात् यस्मात् पृथक् क्रियते तत्र षष्ठी भवेत् तत्र सप्तमी भवेत् इति। एवमेव अत्र निर्धारणे षष्ठी वर्तते। यदा अनेकानि स्वरूपवन्ति पदानि भवन्ति तेषु एकः शिष्यते। पुनः इदानीं जिज्ञासा भवति अत्र रामद्वयम् आसीत् कः शिष्टः कश्च गतः इति। भवद्भिरुक्तम् एकः शिष्यते। अत्र द्वयम् अस्ति पूर्वः शिष्टः परोवा शिष्टः इति निर्धारितं नास्ति। तथा उच्यते न प्रथमा एव शिष्यते। कथमिति एकशब्दस्य प्रथमोऽप्यर्थः एकशब्दस्य प्रथमोऽप्यर्थः एक शिष्यते इति प्रथमा शिष्यते इत्येव अवगन्तव्यम्। तेन द्वितीया शिष्टा इति न ज्ञातव्यम्। यद्यपि स्वरूपं समानम् अस्ति कः शिष्टः कः गतः इति न ज्ञायते। परञ्च एकशब्दस्य
बोधनात् अत्र प्रथमा शिष्यते। अतएव यदि अक्के यदि मधुविन्देत किमर्थं प्रथमं पर्वतं व्रजेत्? अतः यदि प्राथम्येन सदृश्यते चेत् तदा द्वितीयस्य शेषस्य औचित्यं नास्ति। अतः यः प्रथमः स एव शिष्यते, तेन यः प्रथमा राम सशिष्टः जातः। एवं च द्वित्वबोधाय तत्र द्विवचनं कृतमिति। पुनरिदानीं जिज्ञासा भवति, हरि ओम्, अस्ति कश्चित् विद्यः अस्ति यन्त्रस्य भवतु जानाति वा समाधातुं यन्त्रम्? हरि ओम्। इदानीं प्रश्नः आगतः अस्ति, एकं समाधानमपि दास्यते। प्रथमं व्याख्यानं सर्वं श्रोतव्यं। प्रश्नकालः अस्माभिः स्थापयिष्यते। इदानीं मया उक्तम् एकः शिष्यते, तत्र अन्यतमेषु अन्यतरेषु एकः कः शिष्यः? तदा यदा प्रथमः प्राप्यते चेत् तदा व्याख्या कर्तव्यरुच्यते एक शब्दः एकः अन्ये प्रधाने केवले। तो प्रधाने अर्थेपि अस्ति, अतः यः प्रथमे अर्थेपि अस्ति, अतः यः प्रथमा स शिष्यते इति व्याख्यानं कृतम्। अतः यः प्रथमः अस्तु, इदानीं ध्वनिः गमिष्यति, चिन्ता मास्तु। अस्तु, तो इदानीं मया उक्तं, ध्वनिर्गच्छति वा? इदानीं मया उक्तं यत्र समान स्वरूपवन्तः यदि अनेके शब्दाः भवन्ति तेषु एकः यः प्रथमः स शिष्यते इति तस्य अर्थः अस्ति। इदानीम् एक विभक्तौ इति अस्ति, स्वरूपाणाम् एकस्य एक विभक्तौ, पुनश्च एक इत्यस्य मया एकः इति अर्थः कृतः अस्ति, एकः इति अर्थः कृतः अस्ति, प्रथमा इति अर्थः कृतः अस्ति। एकः शिष्यते, स च कः? प्रथमा इति। इदानीं शेषपदार्थः कः? शेषपदार्थस्य अन्य निवृत्तिपूर्वकम् अवस्थानं शेषः। इतरस्य अन्यस्य निवृत्तिपूर्वकं यः शिष्यते स शेषः। यः द्वितीयः आसीत् तस्य निर्गमनं जातं, तस्य निर्गमनात् अनन्तरं यः प्रथमा अस्ति स शिष्यते इति। इदानीं राम इति जातं, पुनश्च एक विभक्तौ अस्ति, एक विभक्तौ, अत्र विभक्तौ इत्यत्र सप्तमी विभक्ति अस्ति वैशेषिके। यतोहि आधार स्त्रिधा इति अस्माभिः ज्ञायते, औपश्लेषिकः वैशेषिकः अभिव्यापकश्च। अत्र वैशेषिकः अस्ति, विषये सप्तमी अस्ति। एतेन अर्थः भवति एक विभक्ति विषये, एक अर्थः क्रियते एक विभक्ति विषये। पुनश्च अत्रापि एक शब्द आगतः अस्ति, अत्र एक इत्यस्य समान अर्थः भवन्तः पश्यन्तु।
क्वचित् एक इत्यस्य एक संख्यार्थ, क्वचित् एक इत्यस्य प्रथमार्थ, क्वचित् एक इत्यस्य समानार्थ। एक विभक्तौ इत्यत्र एक इत्यस्य समान अर्थः क्रियते चेत् तदा समान विभक्तौ विषये समान विभक्ति विषये इति अर्थः क्रियते। एतेन ज्ञायते अत्र एकशेषे एक विभक्तौ सारूप्य उपलक्षणम् अस्ति, तत्र निमित्तपरकं नास्ति। अतः विभक्तिर्भवेत् न वा भवेत् विचिकित्सा नास्ति, भविष्यति काले भवेत् तत्रापि विचिकित्सा नास्ति। अतएव एका पक्ष महाभाष्ये स्वीकृता प्रातिपदिकानाम् एकशेषः। अत्र विभक्ते अपेक्षा नास्ति। प्रातिपदिकं समानं दृष्टम्, अनेकं च समानं प्रातिपदिकं दृष्टं, तत्र एकशेष्यते इति। अत्र विभक्ते अपेक्षा नास्ति। यत्तस्मात् प्रातिपदिकात् परं सु भवेत्, औ भवेत्, जस् भवेत्, अम् भवेत्, का भवेत्, विचिकित्सा नास्ति। विभक्ति विषये इदानीम् अस्ति, तथापि अलम् भविष्यत् काले स्यात्, तदाप्यलम् इत्येकः पक्षः इदानीं विचार्यते। अतः अस्मिन् पक्षे प्रातिपदिकानाम् एकशेषः इत्येकः पक्षः अस्ति। तत्र विभक्ति सारूप्य उपलक्षणम् अस्ति, अर्थात् समान विभक्तौ सत्याम् यदि पदम स्वरूपम स्यात् तदा एकशेषः कार्यः। एतेन सुविभक्तौ करिष्यमाणे कृते विद्यमाने वा यदि रामः अद्वितीयोऽपि तथैव तादृश एव रामः उभयत्र समानः विभक्ति। एकः रामः अस्ति। छात्रेण मया पृष्टः राम शब्दस्य रूपं वदेत्। स उत्थाय उक्तवान् रामः रामो रामा रामं रामो रामानिति। अहं द्वितीयं छात्रं पृष्टवान् त्वमपि राम शब्दस्य रूपं ब्रूहि। सोऽपि उक्तवान् रामा रामो रामा रामं रामो रामा। द्वयोः अपि छात्रयोः उक्तयोः शब्दयोः क्वापि अन्तरं नासीत्, समानमेव। अनेन यदुक्तं यथा अनेन यदुक्तं तथा समानमेव आसीत्। अतः मया उक्तं समानं रूपम् एतयोः द्वयोः, अतः अन्यतरः शेषः ज्ञातम्। इदानीं सुविभक्तिः कृता, सर्वत्र समानमेव आसीत् इति। अतः तत्र विभक्ति पदं सारूप्य उपलक्षणम् इति मनोरमाया मूले लिखितं भवेत् इति। इदानीम् उपलक्षणम् इति एकं पदम् आगतम्। उपलक्षणं किं भवति तस्य ज्ञातव्यम्। अविद्यमानं सद्व्यावर्तकम् उपलक्षणम्। अविद्यमानं सत् व्यावर्तकम् उपलक्षणम्। किं लिखितम्? अविद्यमानं सत् व्यावर्तकम् उपलक्षणम्। एकं भवति विशेषणं, तस्यापि लक्षणं लेख्यं। विद्यमानं सत् व्यावर्तकं विशेषणं। विद्यमानं सत् व्यावर्तकं विशेषणं लिखितम्। उभयो अंतरं जानी। उपलक्षणम् इत्यस्य अस्ति अविद्यमानं सद्व्यावर्तकम् उपलक्षणम्। विशेषणम् इत्यस्य अस्ति विद्यमानं सद्व्यावर्तकम्। उभयो अंतरं पश्य। काकवन्तो देवदत्तस्य गेहा। कश्चित् पृष्टवान् अयि भो देवदत्तस्य गृहं किमस्ति, गेहा का अस्ति? स उक्तवान्
यस्मिन् गेहे काका स्थिता अस्ति स गेहा देवदत्तस्य अस्ति सहितो निर्गत यावत् तत्र प्राप्तवान् तावत् स काकः ततः उड्डितः। इदानीं काकः नास्ति। तदा वदति असौ तु देवदत्तस्य गृहः भवितुं नार्हति, यतोहि काकवन्तो देवदत्तस्य गृहः। इदानीं काकः न दृश्यते। अतः इदानीन्तनकाले अविद्यमानेऽपि काके देवदत्तस्य गृहं भवितुमर्हति। एतदुपलक्षणमस्ति ज्ञातवान्। परञ्च विशेषं यद् भवति तत्र विद्यमानता आवश्यकी स्यात्। देवदत्त नामकः छात्रः आयाहि इति। इदानीं सर्वेपि छात्राः स्थिताः सन्ति। सत्सु अनेकेषु छात्रेषु देवदत्त नामकः छात्रोऽपि विद्यमानः अस्ति। अतः देवदत्त इति विशेषण नामोच्चारणेन सह इतरेभ्यः छात्रेभ्यः पृथक् भवति। अतः विशेषणं भेदकम् अपि उच्यते, विशेष्यं भेद्यम् अपि उच्यते। विशेषणं विशेष्येन बहुलम् इति सूत्रमेकम् अस्ति। तत्र विशेषणम् इत्यस्य भेदकम् अस्ति न वा? भेदकं भेद्येन स समस्यते इति तत्र सूत्रस्य अर्थः। अतः काकवन्तो देवदत्तस्य गेहः इत्यत्र इदानीं काकस्य अविद्यमाने सत्यपि देवदत्तस्य गेहः ज्ञायते एव इति उपलक्षणम्। उपलक्षणम् इत्यस्य अन्यदपि उदाहरणम् अस्ति। तत्र यथा उक्तं काकेभ्यो दधिरक्षितम्। कश्चित् गुरुरासीत्, छात्रम् उक्तवान् काकेभ्यो दधिरक्षतां तावदहं कक्षातः आगच्छामि इति। स छात्रः दृष्टवान्, इतस्ततः दृष्टवान्, काकः नागतः। परञ्च तत्र मार्जालः बिडालः आगतः। स बिडालः आगत्य दधि भुक्त्वा निर्गतः। गुरुर् आगत्य पृष्टे अयि भो दधि किं जातमिति। मार्जारेण भुक्तमिति। त्वया उक्तं काकेभ्यो दधिरक्षतामिति, काकः नागतः। अतः काकेन तु सुरक्षितमासीदेव, परञ्च मार्जारः आगतश्चेत् किं करवाणि। मार्जारेण व्यावृता भवता तु नोक्तमासीत्। मूर्ख, मम अभिप्रायः आसीत् दधिरक्षणस्य। अतः काक सहित ये दध्युपघातकाः अन्ये जीवाः तेभ्यः सर्वेभ्यः दधिरक्षतामिति। अतः स्वबोधकत्वे सति स्वेतरबोधकत्वम्। अतः दध्यु स्वबोधकत्वे सति स्वेतरबोधकत्वम्। अतः दध्युपघातकाः या काका तद्बोधकत्वे सति काकेतराः ये सन्ति दध्युपघातकाः अन्ये तेषामपि बोधकम्। अतः इदानीम् अत्र प्रौढमरोन्मायम् उच्यते विभक्तौ इति, एक विभक्तौ इति सारूप्ये उपलक्षणम्। अर्थात समान विभक्तौ सति यदि समानं रूपं भवेत् चेत् तदा तत्र एकशेषः इति अभिप्रायः अस्ति। परञ्च अत्र द्वितीयमपि व्याख्यानम् अग्रे अस्ति। कश्चित् वदति अयि भो एवं न, एक विभक्तौ इत्यस्य आवृत्तिः कार्या, एक विभक्तौ इत्यस्य आवृत्तिः कार्या। तेन एतदपि भविष्यति समान विभक्तौ स्वरूपाः ये शब्दाः तेषु एकः शिष्यते एक विभक्तौ परतः इत्यपि व्याख्यानम्। परञ्च एतद् व्याख्यानं तथा सुसङ्गतं स्यात् यदा विभक्तानामप्येकशेषः यदि पक्षः आश्रियते। यतोहि एक विभक्तौ परतः इति व्याख्यानं यदि क्रियते चेत् तदा तत्र तु विभक्तिरावश्यकी स्यात्। अतः यदि एक विभक्तौ परतः इत्येव क्रियते चेत् तदा समानरूप स्वरूपे एक विभक्तौ इति नागच्छति। तेन विरूपाणामपि एकशेषः भवितुमर्हति। तेन कानि एकः जननीवाचकः मातृशब्दः अस्ति, अपरश्च परिच्छेत्रिवाचकः मातृशब्दः अस्ति। अस्य रूपं
प्रथमाया एकवचने समानम। माता तत्रापि माता समानं रूपमस्ति, परञ्च द्विवचने जननीवाची मातृशब्दस्य मातरौ इति, परिचेत्रिवाची मातृशब्दस्य मातारौ इति, बहुवचनेऽपि तथा भेदः। जननीवाची मातृशब्दस्य मातरः इति, अपरिचेत्रिवाची शब्दस्य मातारः इति, परञ्च एक विभक्तौ इत्यस्य इति सारूप्ये न ग्रहणं स्यात्, तदा तु मातृशब्दस्तु प्रातिपदिकं समानमेव अस्ति, तत्रापि एकशेषः भवितुमर्हति। अतः उक्तम् एक विभक्तौ इति सारूप्ये उपलक्षणम् अस्ति। यदि उभाभ्यां मातृ प्रातिपदिकाभ्यां यदि अविभक्तौ क्रियते चेत्, विभक्ति क्रियते चेत्, तदा यदि द्वयोः प्रातिपदिकयोः समानं रूपं स्यात् तदा एव एकशेषः। एतत्तु तदा एव भवितुमर्हति यदा एकविभक्तौ सारूप्ये उपलक्षणं स्यात्। अत एव एकविभक्तौ सारूप्ये उपलक्षणम् इति प्रौढमनोरमाया मूले लिखितमस्ति। पुनश्च एकम् अन्यदपि व्याख्यानम् अस्ति। विभक्ति इत्यस्य यदि केवल विभक्तिरेव अर्थः क्रियते चेत् तदा हरिण स्त्री वाची हरिणी शब्द, हरित वर्णवाची हरिणी शब्द। अत्र द्वयोः हरिणी शब्दस्य विभक्तौ समानमेव रूपम्, विभक्तौ समानेव रूपम्, तदा अत्रापि एकशेषः भवितुमर्हति। विभक्तौ समानमेव, हरित वर्णवाची अस्ति, वर्णात् धनुदात्तात् तोपधातो न इति सूत्रेण वर्णवाची या शब्दः अस्ति तत्र या तकारः अस्ति तस्य नकारः आदेशः भवति। स्त्रीत्व विवक्षायां निष्प्रत्योऽपि भवति इति। तेन हरिन् इ अत्र रेफादनन्तरं नकारः णत्वं भवति, हरिणी इति अस्ति। हरिण इत्यस्य स्त्री हरिणी अस्ति, पुंजोगादाख्यायाम् अत्रापि ङीस् अस्ति, हरिणी अस्ति। द्वयोः समानं रूपं भवति विभक्ति इत्यस्य। परञ्च विभक्ति इत्यस्य यदि प्रत्ययत्वेन उपलक्षणं क्रियते चेत् तदा कस्यामपि विभक्तौ यथा अर्थः क्रियते कस्यामपि प्रत्ययो विरूपं न भवेत् चेत् तदा एव एकशेषः। तदा एकस्य तद्धित प्रकरणे हरिणा इति रूपम्, अपरस्य हरिता इति रूपम्। अतः विभक्तौ सारूप्येऽपि तद्धितादौ वैरूप्यम्। अतएव उच्यते विभक्तिपदं प्रत्ययस्यापि उपलक्षणं वर्तते। तेन च यावत् प्रत्ययाः सन्ति सुबन्त भवेत्, तद्धित वा भवेत्, स्त्रीलिंग वा प्रत्ययः भवेत्, क्वापि यदि वैरूप्यं न स्यात् तदा एव एकशेषः। ते अनेन तु हरिण स्त्री हरिण वर्णवाची स्त्री एतयोरपि एकशेषः भवितुं नार्हति। एवच एवमेव जननीवाची मातृशब्दस्य परिचेत्रीवाची मातृशब्दस्यापि एकशेषः भवितुं नार्हति। यतो हि सुविभक्तौ रूपस्य सारूप्येऽपि औजसादौ तत्र सारूप्यं नास्ति, वैरूप्यम् अस्ति। अतः सिद्धांत कौमुद्याम् अतएव लिखितम् अस्ति स्वरूपाणाम् इत्यस्य अर्थः यत् कस्यामपि विभक्तौ वैरूप्यं न दृष्टं, स्वरूपाणि एव दृष्टानि एव इति पुनः जिज्ञासा भवति। सूत्रे तु एव पदं नास्ति, परञ्च सिद्धांत कौमुद्यां स्वरूपाणि एव दृष्टानि एव पदं कुतः आगतमिति इदानीं जिज्ञासा भवति। तदा वदति स्वरूपाणाम् एकशेष विभक्तौ, स्वरूपाणाम् एकशेष एक विभक्तौ
इत्यस्मात् सूत्रात् अनन्तरम् अव्यवहितम् अनन्तरम् एकं सूत्रमस्ति वृद्धो यूना तल्लक्षणस्यैव विशेषः अव्यवहितम् अनन्तरम् अस्ति। अस्मात् सूत्रात् एव कार्यस्य अनुकर्षः अस्ति अथवा अपकर्षः अस्ति उभयं प्रयुज्यते। शब्दरत्ने लिखितम् अस्ति अपकर्षणं वा भवेत् अनुकर्षणं वा भवेत्। अग्रिमात् सूत्रात् पूर्वस्मिन् सूत्रे गृह्यमाने सति अनुकर्षणम् अपकर्षणं वा उच्यते, परञ्च उपरिष्टात् सूत्रात् अनन्तरं गृह्यमाने सति अनुवृत्तिरिति उच्यते। तस्यापि उदाहरणं ज्ञायताम्। स्वरूपाणाम् एकशेष एकविभक्तौ इत्यस्मात् सूत्रात् अव्यवहित पूर्ववर्ती सूत्रम् अस्ति तस्य पुनर्वसोर् नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यम्। गुरुकुलस्य यावत्यः छात्राः सन्ति अष्टाध्यायाः अभ्यस्ताः सन्ति इति जानीमः। अतः अष्टाध्याय्यां तत्र प्रथमाध्यायस्य द्वितीये पादे मन्ये षष्ठे त्रिषष्टिसूत्रम् अस्ति स्वरूपाणाम् एकशेष एकविभक्तौ। ततः पूर्वम् अस्ति तस्य पुनर्वसोर् नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यम् एवं च स्वरूपाणाम् एकशेष एकविभक्तौ इत्यस्मात् सूत्रात् अनन्तरं वर्तते वृद्धो यूना तल्लक्षणस्यैव विशेषः। यदि पूर्वस्मात् सूत्रात् द्वन्द्वे इत्यस्य ग्रहणं तदा तदनुवृत्ति। अतएव अनुद्वन्द्वे इति पदस्य अनुवर्तमाने सत्येव यदि एकशेष प्राप्नोति चेत् तदा द्वन्द्वापवादो एकशेषः मूले प्रौढवर्गे मया किमपि नोच्यते यद् ग्रन्थे लिखितमस्ति तदेव वदामि। एकः अन्योपि पक्षः अस्ति यत् पूर्वस्मात् सूत्रात् द्वन्द्वे इति पदस्य अनुवर्तिर्भवति। अतः चार्थे द्वन्द्वः कृतः परञ्च तत्र दृष्टम् अयि भोः द्वन्द्वस्य विद्यमानता त्वस्ति परञ्च विद्यमानेऽपि द्वन्द्वे यदि स्वरूपः शब्दः स्यात् तदा तत्र एकशेषः स्यादिति। अतः द्वन्द्वापवादः एकशेषः। अतः द्वन्द्वं प्रवाद्य एकशेषः क्रियते। तया अपवादः भवति सबलीयान् भवति। अतः सामान्य सूत्रम् उत्सर्ग शास्त्रम् अपवाद शास्त्रं विहाय एव प्रवर्तते। प्रकल्प्य चापवाद विषयं ततोत्सर्गो अविनिविशते इति परिभाषा वर्तते। अर्थात् अपवाद शास्त्रं बुद्धौ निधाय पुनश्च सामान्य शास्त्रस्य प्रवृत्तिर्जायते। यद्येवं न स्यात् तदा यत्र गुणस्य प्राप्ति तत्रैव वृद्धेः प्राप्ति। यत्र गुणस्य प्राप्ति तत्रैव वृद्धेः प्राप्ति। यतो हि आद्गुणः ब्रूते अचि परे अकः अचि परे पूर्व परयो गुणादेशस्य अवृद्धिरेचि ब्रूते एचि परे वृद्धि स्यात् तदा अचि तु एचि आगच्छत्येव। यत्र यत्र वृद्धेः प्रसंगस्तत्र तत् गुणस्य प्रसंगः। सर्वत्र यदि गुणेन भाव्यं स्यात् तदा वृद्धिः को हरिद्वारेण गमिष्यति वा। अतः गुणापवादो वृद्धि। अतः वृद्धि विषयं परित्यज्य एव गुणस्य प्रवृत्तिर्भवति। तथैव यहापि यदि द्वन्द्वस्य प्राप्तिरस्ति पुरश्च तत्र स्वरूपं यदि दृश्यते चेत् एकशेषस्य तत्र प्राप्तिरस्ति चेत् तदा एकशेष प्रदेशं विषयं वा विहाय तत्र द्वन्द्वस्य। अतः हरिश्च हरश्च अत्र आनुपूर्वी समानं नास्ति। अतः हरिहरौ इति द्वन्द्वसमासः क्रियते। परञ्च रामश्च रामस्य इत्यत्र चार्थे द्वन्द्वः इत्यनेन द्वन्द्वस्य प्राप्तौ सत्यामपि
द्वयोः राम शब्दयो समानानुपूर्वकत्वात् अत्र एकशेषेण वादः भवति। ज्ञातं? परञ्च इदमपि ज्ञातव्यम्, इतरेतरद्वन्द्वस्यैव अयम् अपवादः, न तु समाहारस्य इति, न तु समाहारस्य इति। अतः यदि समाहारस्य अपवादस्य यदि द्वन्द्वौ इत्यस्य आवृत्तिं न स्यात् तदा यथा द्वन्द्वे प्रसक्तिरस्ति इतरेतरद्वन्द्वे व्याख्याने प्रौढमनोरमायां तद्दत्तम् अस्ति। इतरेतरद्वन्द्वस्य एव बाधः न तु समाहारस्य। पश्यन्तु भवन्तः, यदि इतरस्यापि वादः स्यात्, इतरस्यापि यदि वादः स्यात् तदा करौ इति, करश्च करश्च इति करौ इति इतरेतरद्वन्द्वः अस्ति। परञ्च ब्रूयते अयो करस्तु प्राण्यङ्गं वर्तते, द्वन्द्वश्च प्राणितूर्जसेनाङ्गानाम्, अनेन तु एकवद्भावः स्यात्। यदि एकवद्भावः स्यात् तेन करौ इति न स्यात्, करम् इति स्यात्। तदा ब्रूते अतः अत्र उच्यते यत् एकस्य इतरेतरद्वन्द्वस्य एव अपवादभूतो वर्तते, समाहारस्य अपवादभूतः नास्ति। पुनः इदानीं जिज्ञासा भवति, यदि स्वरूप इति भवद्भिः कृतं तदा एकं सूत्रम् अस्ति, इदितो नुम् धातुः, इदितो नुम् धातुः, यस्य स इदित् तस्मात् इदितो धातुः। अत्र इत् समानमेव अस्ति, यतोहि बहुव्रीहि समासः क्रियते अनेकमन्य पदार्थे इति सूत्रेण। अनेकं सूत्रम् अनेकं सुबन्तम् अन्य पदार्थे विद्यमाने सद् समस्यते इति। इत् यस्य तद्वयोः अपि इत् प्रातिपदिकयोः अनन्तरं सुविभक्तिरेव अस्ति, समानमेव अस्ति। परञ्च अत्र द्वन्द्वसमासः नास्ति, अत्र द्वन्द्वसमासः नास्ति। अतः अत्र अस्य प्रवृत्तिः न। अत एव उच्यते पूर्वस्मात् सूत्रात् द्वन्द्वे इत्यस्य अनुवृत्तिः कार्या। यद्येवं न क्रियते चेत् तदा सर्वत्र समासेषु आनुपूर्वी स्वरूपवताम् अनेकेषां पदानाम् एकशेषः भवितुमर्हति। परञ्च भाष्यकारेण तथा न कृतमिति। इदितो नुम् धातोः इत्यत्र इदितो इति वारद्वयविधः अस्ति, यतोहि तत्र द्वन्द्वसमासः नास्ति, तत्र तु बहुव्रीहिः अस्ति। अत एव अन्यत्र अस्य प्रसक्तिर्नास्ति। द्वन्द्वसमासे एव यदि समानरूपवन्तः अनेके शब्दाः स्युः तत्रैव एकशेषः इति स्यादिति। अन्यदपि उच्यते द्वन्द्वसमासे कथमिति। एकम् अस्ति पन्थानु, पन्थानु इति पथिन् शब्दः अस्ति, द्विवचने क्रियते, तत्र पथिञ्च पथिञ्च इति क्रियते। अत्र यदि विभक्त्यन्तानाम् एकशेषः अस्ति तदा विभक्त्यन्तानाम् एकशेषः क्रियते चेत् तदा पथिन् सु पथिन् सु, अत्र तु समानमेव अस्ति। यदि प्रातिपदिकस्य लुक् क्रियते चेत् यतोहि यः लुक् भवति स अन्तरङ्गत्वात् तत्र बलवान् अस्ति, अतः प्रथमं लुक् भवति अनन्तरं समुदायः आगच्छति। तदा तत्र कृते सति तत्र समासान्तरप्रत्ययस्य आपत्तिः भवितुमर्हति। अतः द्वन्द्वसमासे एव यदि सारूप्यं स्यात् तदा तत्र एकशेषः भवेत् इति ग्रन्थकारस्य आशयः अस्ति। इत्थञ्च अने यानी समान विभक्तौ विषये यदि समान रूपवन्तः आनुपूर्वी स्वरूपवन्तः
अनेके शब्दा स्युः तदा तेषु एकः प्रथमः यः शब्दः स शिष्यते शिष्य यः शिष्यते स लुप्यमानस्याप्यर्थः विदायी भवति अतः द्वयोरपि बोधस्य तद्बोधनाय द्विवचनस्य औविभक्तिरागच्छति बहुत्व विवक्षायां तत्र बहुवचन विभक्ति जस् विभक्तिरायाति एतेन एकस्यापि विद्यमाने द्वयो बहुनां बोधः जायते इति एतच्च सामान्यतया अस्य प्रतिपदं प्रतिपदार्थम् इदानीम् अस्माभिः विवेचितम् अस्ति पुनः अनन्तरं चर्चा भविष्यति छायादिकम् अपि आगतम् आसीत् अस्माभिः विस्मृतम् अस्तु